ध्यायन्ति योगिनः कामदं मोक्षदं तस्मादोङ्काराय नमो नमः। ओङ्कारबिन्दु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मादोङ्काराय नमो नमः। ओङ्काराय नमो नमः। नमन्ति मुनयः सर्वे नमन्त्यप्सरसाङ्गणाः नराणामादिदेवानां नकाराय नमो नमः। नकाराय नमो नमः। ॐ मं महत्तत्त्वं महादेवप्रियं ज्ञानप्रदं परम् महापापहरं तस्मात् मकाराय नमो नमः। मकाराय नमो नमः। ॐ शिवं शान्तं शिवाकारं शिवानुग्रहकारणं महापापहरं तस्मात् शिकाराय नमो नमः। शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणम् वामशक्तिधरं देवं वकाराय नमो नमः। वकाराय नमो नमः। ॐ यं यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकाराय नमो नमः। यकाराय नमो नमः। ॐ यः क्षीराम्बुधिमन्थनोद्भव महाहालाहलं भीकरं दृष्ट्वा तत्र पलायिता सुरगणा नारायणादीन्तरा नारायणादीन्तरा। सम्पीत्वा परिपालय जगदिदं विश्वाधिकं शङ्करं सेव्यो नः सकलापदं परिहरन् कैलासवासी विभुः। षडक्षरमिदं स्तोत्रम् यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति। ह्यपमृत्युभयं कुतः? ह्यपमृत्युभयं कुतः? यत्कृत्यं तन्न कृतं यदकृत्यं कृत्यवत्तदाचरितम् उभयो प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितं तव नामाक्षरद्वयोच्चरितं शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा भज नमः शिवमेव निरन्तरं भज नमः शिवमेव निरन्तरम्।
रत्नैकल्पितमासनम् हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितम् मृगमदामोदाङ्कितम् चन्दनम् जाजी चम्पक बिल्वपत्र रचितम् पुष्पम् च धूपम् तथा दीपम् देवदयानिधे पशुपते हृत्कल्पितम् गृह्यता सौवर्णे मणिखण्डरत्नरचिते पात्रे घृतम् पायसम् भक्ष्यम् पञ्चविधम् पयोदधियुतम् रम्भाफलम् स्वादुदम् शाकानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलम् मनसा मया विरचितम् भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् चादर्शकम् निर्मलम् वीणाभेरि मृदङ्गकाहलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतिस्तुतिर्बहुविधा एतत् समस्तम् मया सङ्कल्पेन समर्पितम् तव विभो पूजाम् गृहाण प्रभो आत्मा त्वम् गिरिजामतिः सहचरा प्राणाः शरीरम् गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदयो प्रदक्षिणविधिः स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलम् शम्भो तवाराधनम् शम्भो तवाराधनम् करचरणकृतम् वा कर्म वाक्कायजम् वा श्रवणनयनजम् वा मानसम् वा पराधम् विहितमविहितम् वा सर्वमेतत्क्षमस्व शिव शिव करुणाब्धे श्रीमहादेव शम्भो शम्भो अग्निनेत्राय घोरसंहारः